अस्तु। अद्य किमपि संशयः अस्ति वा भगिनी? मधुमती भगिनी, भवती संशयाः सन्ति इति उक्तवती किल? आं भगिनि। वदतु भगिनी, कः संशयः? कथं ज्ञातव्यम् इति एकः प्रश्नः अस्ति किल? अत्र गृहपाठमेव अहम् एकवारं गृहपाठ शेर् करोमि। एकनिमिषं शेर् करोमि। वदतु भगिनी, अत्र प्रश्नाः सन्ति। एकनिमिषम्। I think it's question number 9. Question number 9. I think so. प्रथमगणस्य षष्ठगणस्य च विकरणप्रत्ययः कः? न question number 7. कति गणाः सन्ति? कति गणाः question number 7. सन्ति? कः धातु कस्मिन् गणे भवति इति कः निर्दिशति? कः निर्दिशति? कः धातुः कस्मिन् गणे भवति इति? I don't know the answer. विकरणप्रत्ययः किल? विकरणप्रत्ययः एव। अच्छा, ओके so shan shap तते विकरणप्रत्ययः एव निर्देशं निर्दिशति। गण धातु कः धातुः कस्मिन् गणे भवति इति विकरणप्रत्ययः एव निर्दिशति। अतः स्लैड् मध्ये अपि अस्ति तस्मिन् विषये। एकनिमिषम्। अत्र द्वितीयवर्गे इति चिन्तयामि। तत्र स्लैड् मध्ये धातुः इत्युक्ते किं करोति, विकरणप्रत्ययः किं करोति, एतस्मिन् विषये अत्र अस्ति। प्रत्येकस्य गणस्य एकः विकरणप्रत्ययः अस्ति, अतः प्रत्येकस्य गणस्य सर्वेषां धातूनां रूपाणि ज्ञातुं। अहं स्लैड् एकवारं तत् स्लैड् एव अहं दर्शयिष्यामि। 27/8/25 that week. 27th August. I think it was the first day. फस्ट् स्लैड् धातुगणपरिचयः तत्र एव सन्ति। अत्र पठति इति धातु इत्युक्ते किं निर्दिशति, विकरणप्रत्ययः गणं निर्दिशति। अतः धातुः कस्मिन् गणे भवति इति विकरणप्रत्ययः एव निर्दिशति। धन्यवादः। किमपि अन्ये प्रश्नाः सन्ति वा? The question that you picked up, Vadi, Tudadi, how do you, question number 9. Question number 9. अत्र प्रथमगणः इत्युक्ते द्वादिगणः, षष्ठगणः इत्युक्ते तुदादिगणः। So is it because of guna okay, gunakaryam bhavati asti? Okay. Yeah. प्रथमगणे गुणकार्यं भवति, षष्ठगणे गुणकार्यं न भवति।
आं भगिनि धन्यवादः। किमपि अन्ये प्रश्नाः सन्ति वा? नास्ति चेत् वयम् अद्यतनपाठं किम् इति पश्यामः। पाठः And अद्य also which, sorry ma'am, also which dhatu belongs to which gana? You know, for us to even do the, you'd ask for the let lakara and all that. So, Krish, for example, I had to go to the tabular column that you had given and I had to search from there and do it. Is that the way to do, or is there any other way to? Is there any other rule? No. See, भवती जानाति किल, अजन्तधातु इत्युक्ते अत्र किं भवति, हलन्तधातौ इत्युक्ते तत्र किं भवति इति। अतः केवलम् अत्र एतेषु 6th क्वेश्चन वा एतस्मिन् विषये भवती पृच्छति वा? एते धातवः कीदृशाः धातवः? So you have to say what dhatu is it. One is it ajanta dhatu or halanta dhatu? Then Vadiva tudadiva. For that we have to go to Excel, the tabular column that you have given, to check. If you want, you can go and refer there. Yeah. But otherwise, there is no other. No, you can go to Ashtadhyayi website. So it is basically one cannot remember all that, right? I mean, only by practice. So there is no other way to check, but for going back to the. Yeah, you have to go to Dhatu Pata always. Tatra gatva eva drashtavyam. Atra kim asti dhatuhu. See, Krish dhatuhu itself, Vadigane api bhavati. Tudadigane api bhavati. Krish dhatuhu. अत्र कृष् धातुः पश्यामः चेत् किन्तु रूपे एव भिन्नः भेदः अस्ति। एकनिमेषम्। क्षम्यताम्। अत्र कृष् धातुः भ्वादिगणे अपि अस्ति, तुदादिगणे अपि अस्ति किल? अहं न शेर् कृतवती, एकनिमिषम्। इदानीं दृश्यते वा? सो भ्वादिगणे कृष् धातुः अस्ति, तत्र गुणः भवति इति कारणेन ऋ स्थाने अर् आदेशः भवति, अतः रूपं कृषति, क्षम्यतां, कर्षति इति भवति। कर्षति एव, क्षम्यतां, कर्षति इति भवति। किन्तु तुदादिगणे गुणः न भवति, अतः कृषति इति एव भवति। I had this doubt, so I didn't write the answer because. So Karshati. It's okay, you can write. Maybe next time I will tell you the Gana number or Gana name. But it's okay, you can write in both the forms, nothing wrong, because both the forms mean the same here. I didn't check only. It is Karshati is something that one has heard. Krishati also has, I've heard, so I had a doubt which was right, which was wrong. So. See, Panini किं कृतवान् इत्युक्ते, see, भाषा आदौ एव आगतवन्तः, तदनन्तरम् एव व्याकरणं। सो पाणिनि किमपि श्रुतवान्, तेषां व्याकरणं लिखितवान्। सो कस्मिन् प्रदेशे कृष् इति तस्य प्रयोगः कर्षति इति आसीत्, कस्मिंश्चित् प्रयोगे कृषति इति आसीत्। डैलाग् डिफरेन्स् भवति किल? So in some part of the area they had the usage of krish as karshati. They were speaking it as karshati for forming. In some part of the area they were using it as krishati. So whichever form Panini Shrutavan, whichever word he came to know about, he wrote a Vyakaranam for that.
So krishati is also correct only, karshati is also correct only, but the only difference is the gana based on the guna. So if guna happens, it belongs to bhwadi gana, and therefore the form is karshati. If we use the word krishati, then it belongs to tudadi gana, and there the gana doesn't happen. I mean guna doesn't happen. So, but meaning wise both are same. Arte samanameva. Kevalam rupe bedaha asti. So always go back to Ashtadhyayi and refer there. It's always better to go to Ashtadhyayi, and in Dhatu Pata you have to refer the Dhatu. Okay? Similarly, sorry, I'm asking too many things, but sta No. dhatu again, I don't know how to write the, answer that question. I know sta is tishtati. It is something like the other dhatus also that you explained, that it's not a direct this thing. There's another, rule. And then, Akaranta. See, in Bhadigane, all the Akaranta dhatus will have Dhatvadesha. Dhatvadesha means normally we will have only Varna as Adesha. Kila. In Guna, what will happen? Istane Ekaraha Adesha Bhavati. Kintu Atra Akaranta Dhatau Dhatu Eva Adesha Bhavati. उदाहरणार्थं पादातु स्वीकुर्मः अत्र पादातु तस्य लट्लकाररूपं पिबति किन्तु तत्र सूत्रमेव अस्ति एतत् सूत्रं किं वदति इत्युक्ते आकारान्तधातुः उदाहरणार्थम् अत्र पादातु फार् दट् पिब् इस् आदेश अतः पिब् इति आगच्छति पास्थाने तादृशं फार् घ्राधातुः जिग्र इस् द आदेश अतः जिग्र इति आदेशः भवति तत्र अतः जिग्रति तादृशं फार् दम् धातु धमा and for stha dhatu tisht. So what should we take? We should take pa as the pa is the dhatu latlakara roopam pibati. So gunakaryam अत्र गुणकार्यं न भवति गुणकार्यं तत्र न भवति गुणकार्यं केवलं गुणवर्णे एव भवति गुणवर्णाः इत्युक्ते किम् गुणवर्णाः के गुणवर्णाः के इ ऊर् but normally we say gunavarnaha ityukte a I u a also will come there gunavarnaha ityukte the sutram eva asti. Maybe I will teach you sutram also little bit now and then. That way I think it will become lot easier. There is a sutram for gunaha adeng gunaha iti sutram. So what does that sutram says is, it will say what are the guna letters. Ke varnaha guna varnaha bhavati iti tatra adeng gunaha. Adeng gunaha ityukte at yeng gunaha. So what is at ityukte kevalam hrasva akaraha eva at. Adanta ganaha smaranti va? Adanta ganaha ityukte kim? विकरण प्रत्ययः अकार योजयित्वा अङ्गस्य अन्ते केवलम् अकारः श्रूयते पठ धातु पट् योगः अकारः विकरण प्रत्ययः पठ इति भवति स्मरन्ति वा सो अत् इत्युक्ते केवलं ह्रस्व अकारः इति अर्थः अत्र सूत्रे किमस्ति अदेङ् गुणः इत्युक्ते अत् एङ् गुणः अति इत्युक्ते ह्रस्व अकारः येङ् इत्युक्ते माहेश्वरसूत्राणि जानन्ति वा अत्र माहेश्वरसूत्राणि येङ् इत्युक्ते ए वो एतदेव येङ् इत्यस्य वर्णः अतः गुणवर्णः इत्युक्ते अत् येङ् अत् इत्युक्ते अकारः
एङ् इत्युक्ते एकारः ओकारः. सो गुणवर्णाः इत्युक्ते त्रयः वर्णाः. अत् अकारः एकारः ओकारः. These are the three letters you should remember always. Gunavarnaha ityukte a, e, o. Tadrisham vriddhihi. Vriddhivarnaha ityukte vriddhiradeits. Vriddhiradeits ityukte atra vriddhihi ke varnaha. अतः एकनिमिषं क्षम्यता. वृद्धिः आत् ऐच्. आत् इत्युक्ते आकारः. ऐच् इत्युक्ते अत्र माहेश्वरसूत्राणि पश्यन्तु. ऐच् ऐ औ. अतः त्रयः गुणवर्णाः तादृशं त्रयः वृद्धिवर्णाः. यथा अ ए ओ गुणवर्णाः तादृशं वृद्धिवर्णाः इत्युक्ते आ ऐ औ. अतः गुणः इत्युक्ते केवलम् इकारः उकारः ऋकारः तत्रैव भवति. अत्र अकारः अस्ति किल, ऋकारस्य स्थाने अर् इति आदेशः भवति. अकारः तत्र भवति किल, अतः तदपि गुणवर्णः एव. No, my question is, you do the thing with sta or with tisht? Always dhatu bagini, किन्तु धातु स्थाने लट्लकारे आदेशः भवति तिष्ठति. So लट्लकार रूपं for sta dhatu is always tishtati. Okay, but whereas in tavatu rupam it will be stapitavan, stapitavati. There you will use the actual dhatu rupam. Okay, किन्तु for लट्लकार रूपमेव आदेशः भवति. कुत्र आदेशः भवति? पा स्थाने, पा धातुः स्थाने पिब, स्था स्थाने तिष्ठ, ग्रा स्थाने जिग्र. अतः केवलं लट्लकारे रूपं तत्र पिबति इति भवति. So for pa, So it is ip plus a, or is it pib plus a? How do you actually derive that? Pibati? अहं दर्शयामि एकनिमिषम्. अत्र अष्टाध्यायी एव वयं गत्वा पश्यामः. पा स्थाने पिब् इति आदेशः भवति. अतः पा स्थाने पिब् इति लिखतु. तदनन्तरं विकरणप्रत्ययः अकारः तिङ् प्रत्ययः ति योजयतु. अतः पिबति इति भवति. So similarly, stha will become tisht plus karana pratyaya plus ti. अतः तिष्ठति इति भवति. So if you see here, अत्र पश्यतु, पा इति धातुः अस्ति, विकरणप्रत्ययः शप्, विकरणप्रत्यय मूलविकरणप्रत्ययः अस्ति शप्, तिङ् प्रत्ययः ति अस्ति. तदनन्तरम् एतत् सूत्रम् अत्र अस्ति किल, तत् सूत्रेण किं भवति? पा स्थाने पिब् इति आदेशः भवति. शप् स्थाने तस्य विकरणप्रत्ययः अकारः भवति. तिङ् प्रत्ययः ति भवति. अतः पिब् अति पिबति. अत्र पिब् इति धातुः अत्र पिब अस्ति, किन्तु पिब् इति भवति. तत्र अन्यत् सूत्रम् अस्ति, अतो गुणः इत्यनेन अत्र अकारस्य लोपः भवति. तस्मिन् विषये चिन्ता मास्तु. केवलं जानन्तु पा धातुः, तत्र पिब् इति स्थापयतु. तदनन्तरम् अकारः ति योजयतु. तदनन्तरं पिबति इति भवति. Very similar to this is tisht plus a plus t. Same. Sta api tadrishamev. What about pu dhatu? Dirgha ukaraha, pu. तस्मिन् विषये प्रश्नः एव नास्ति किल. So you have to understand
Guna happens only for the guna letters. E, U, R. Okay, you don't have to worry about the rest of the things. I will show you the Excel sheet so that I think spashtam bhavati. See, you have to worry Ajanta. about only vadatu. No, Ajanta Dhatuhu. In that we have U also, isn't it? U also. Yeah. So Asti. gunaha bhavati. Yeah. Gunaha bhavati. Tadanantaram echoyavayavah iti sandhikaryamapi bhavati. So it becomes pavati, is it? Bhu dhatuhu bhavati. U No, it's not sthane. boo. You have given boo. Poo, it was poo. So I didn't understand that. Yeah, poo also same na. Yata bhu, So tadrishameva poo. poo. No, maybe because that's not very commonly used. I didn't know the meaning, so I had a doubt. Pavati was correct or wrong. Pavate. Yeah, it's to purify iti artha. Atmani pada, is it? Atmane pada rupam. Acha, I wrote pavati. So that is Oh. wrong. So always please refer to Ashtadhyayi. Ekavaram tatra gatva pashyantu. You have to always go back to Dhatu Pata. No other way. Only by using the Dhatu again and again, you'll get the Dhatu Parichaya. So until then, you have to keep referring to Dhatu Pata only. No other go. Astu. Yeah. Sorry, I took so much of your time. No worries, Bhagini. Chinta mastu. It's good to get it clarified now and then. किमपि अन्ये प्रश्नाः सन्ति वा? Bhagini, that Krish Dhatu, both the Gana you said, Bhadagana and Tudadigana. In Bhadadigana it is Dvikarmaka Dhatu and in the Tudadi it is Sakarmaka. How do we decide that? You have to know the only based on the concept, Bhagini. Udaharanartham Tr Dhatuhu iti asti Bhadigane. Okay, Tarati. अत्र स्विम्मिंग इत्यपि एकः अर्थः अस्ति क्रॉस इत्यपि एकः अर्थः अस्ति किन्तु यदा वयं टु क्रॉस इति अर्थे उपयोगं कुर्मः तत्र सकर्मक धातु तत्र तृ धातुः सकर्मक इति भवति यदा वयं स्विम्मिंग इति अर्थे प्रयोगं कुर्मः तस्मिन् समये अकर्मक धातु ओके सो अत्र प्रसंगं दृष्ट्वा एव like only by looking at the concept or the context by looking at the sentence only we will be able to decide. So for tarati if you say balakah naukaya nadim tarati ityukte tatra karma padam nadim iti asti atah sakarmaka dhatu किन्तु यदा वयं वदामः बालकः समुद्रे तरति तत्र कर्मपदमेव नास्ति कुत्र सः तरति इत्युक्ते समुद्रे तरति तावदेव तत्र कर्मपदमेव नास्ति अतः अकर्मक धातु किमपि अन्ये प्रश्नाः सन्ति वा पुनः एकवारं महोदय the example which you said for taratiya balaka nadi naukaya tarati balaka the boy is crossing the river using the boat so what is the boy crossing kim tarati nadim tarati atra karma padam asti atah tatra tarati iti sakarmaka dhatu tru iti dhatu sakarmakah किन्तु यदा वयं स्विम्मिंग इति अर्थे प्रयोगं कुर्मः तत्र अकर्मक धातु समुद्रे बालकः तरति तत्र कर्मपदमेव नास्ति अकर्मक धातु धन्यवादः अस्तु अद्य अहम् एकं श्लोकं पाठयितुम् इच्छामि केचन जनाः जानन्ति इति मन्ये किन्तु
एतत् श्लोकम् आवश्यकम् इति कारणेन अहं चिन्तितवती एकवारं कोऽपि पठति वा एतत् श्लोकम्? Can any of you? येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। अत्र किञ्चित् पदच्छेदं कुर्मः, स्पष्टं भवति अर्थः कः इति। येन अक्षरसमाम्नायम् अधिगम्य महेश्वरात्, अनन्तरं सर्वं तदेव कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। तत्र अक्षरसमाम्नायम् इत्युक्ते अक्षराणां समूहः। तत्र अक्षराणां समूहः इत्युक्ते कंपैलेशन् आफ् लेटर्स्। इदानीं वयं दृष्टवन्तः किल माहेश्वरसूत्राणि, तदेव तस्मिन् विषये एव अत्र अक्षराणां समूहः इत्युक्ते माहेश्वरसूत्राणि तदेव सूचयति। तत्र किं भवति? अक्षरस्य समूहः, अक्षराणां समूहः। अतः अक्षरसमाम्नायम् इत्युक्ते अक्षराणां समूहः, अ कंपैलेशन् आफ् लेटर्स्, ग्रूप् आफ् लेटर्स् इति अर्थः। अधिगम्य इत्युक्ते ज्ञातवान्, अवगतवान् इति अर्थः। अत्र कः अवगतवान्? पाणिनि अवगतवान्। कस्मात् अवगतवान्? महेश्वरात् अवगतवान्। किम् अवगतवान्? अक्षराणां समूहः किम् इति अवगतवान्। अक्षराणां समूहं किम् इति पाणिनिः अवगतवान्। कृत्स्नम् इत्युक्ते सम्पूर्णं, कंप्लीट इति अर्थः। कृत्स्नं व्याकरणम् इत्युक्ते सम्पूर्णं व्याकरणं, कंप्लीट ग्रामर। प्रोक्तं, प्रयोगः उक्तं प्रोक्तं, कः सन्धिः? प्रयोगः उक्तं प्रोक्तं, गुणसन्धिः। अकारः उकारः तस्मिन् स्थाने ओकारः आगच्छति। प्रउक्तम् इत्युक्ते उक्तवान्, सेड् इति अर्थः। अतः सम्पूर्णं व्याकरणं महेश्वरः पाणिनिम् उक्तवान्। पाणिनि तत्सर्वं ज्ञात्वा व्याकरणं कृतवान्। अतः तस्मै नमः, तस्मै पाणिनये नमः। एतस्य श्लोकस्य अर्थः कः? पाणिनिः महेश्वरात् वर्णानाम्, अक्षराणां समूहं ज्ञात्वा सः सम्पूर्णं व्याकरणम् अपि कृतवान्। सम्पूर्णव्याकरणं महेश्वरः एव पाणिनिम् उक्तवान्, तदनन्तरं सः कृतवान्। अतः लौकिकव्याकरणं पाणिनिः कृतवान्, तस्मै नमः इति एतस्य श्लोकस्य अर्थः। येन अक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। अतः महेश्वरात् अक्षरसमाम्नायम् अधिगम्य कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। अवगच्छति वा? So the one who learned the compilation of letters from Maheshwara, the one to whom the complete Vyakaranam was taught by Shiva, he is Panini. And Panini, let us salute Panini, let us bow down to Panini. Tasmai Paninaye Namaha. किमपि संशयः अस्ति वा? What is Kritsnam again? कृत्स्नम् इत्युक्ते सम्पूर्णं, कंप्लीट, कंप्लीट ग्रामर, कृत्स्नं व्याकरणं, द कंप्लीट ग्रामर।
proktam, it was said. It was said, yeah, by Maheshwara to Panini. Ha. भगिनी एतद् अधिगम्य तद् व्याकरण व्युत्पत्ति किञ्चित् वदतु भगिनी. अधि इति तद् उपसर्गः वा? अतः लबन्तपदं किल. गम् इति धातुः, गम् इति धातुः, अतः उपसर्गः अत्र योजनेन तत्र लबन्तमेव भवति, त्वान्तपदं न भवति. सो अधिगम्य इत्युक्ते ज्ञात्वा, आफ्टर् अण्डर्स्टाण्डिङ्ग्. अस्तु. अस्तु. माहेश्वरसूत्राणि, अत्र 14 माहेश्वरसूत्राणि सन्ति. ऐ उन् ऋलिक् ए वोङ् ऐ औच् हयवरट् लन् न्यमङ्गण नम झबै घडदश जबगडदश खप चटत चटतौ कपै श सर हल iti Maheshwara Sutrani. So you have to know this Maheshwara Sutrani. Etat mukyam. Etat jananti chet vayam yada sutram patishyamah tasmin same vayam avagantum shaknumah. Atra udaharanatam idanimeva vayam drishtavantah. Gunaha ityukte kim, gunavarnaha ityukte kim, at eng gunaha, atra eng ityukte kim. एङ् अत्र अस्ति ए ओ. अत्र यत् पाटलवर्णे अस्ति तत् सर्वम् इत् वर्णाः इति उच्यन्ते. इत् वर्णाः इत्युक्ते केवलम् उच्चारणार्थं तत्र योजितवन्तः. अत्र केवलं वयम् आ इ उ ऋ ल तादृशं वयं स्मरणं रटनं कर्तुं शक्नुमः. किन्तु तत्र यदा अन्ते किमपि सरल उच्चारणार्थं योजयामः सरलं भवति इति कारणेन एव तत्र अस्ति. अतः ऐ उन् इत्युक्ते अत्र एङ् तत्र केवलम् एकारः ओकारः एव भवति. इङ् तत्र नास्ति, केवलम् उच्चारणार्थं तत्र योजितवन्तः ए ओङ् इति. किन्तु सूत्रे ऐङ् इति अस्ति चेत् तत्र इङ् त्यक्त्वा ए ओ इति एव स्वीकरणीयम्. इङ् तत्र केवलम् उच्चारणार्थं तत्र अस्ति. अतः सूत्रे ऐङ् इति ऐङ् अतेङ् गुणः अदेङ् गुणः इति अस्ति चेत् अत्र ऐङ् इत्युक्ते ए ओ केवलम् एकारः ओकारः एव. तत्र इङ् त्यजतु. तादृशं वृद्धिरादैच् ऐच् इति अस्ति चेत् तत्र चकारः केवलम् उच्चारणार्थम् अस्ति. ऐच् इत्युक्ते केवलम् ऐकारः औकारः एव अस्ति तत्र ऐच्. अतः अन्तिमवर्णः केवलम् उच्चारणार्थं तत्र अस्ति. किन्तु व्याकरणे वयं के वर्णाः सन्ति. अन्न इत्युक्ते केवलम् अकारः इकारः उकारः. एङ् इत्युक्ते केवलम् एकारः ओकारः. ऐच् इत्युक्ते केवलम् ऐकारः औकारः. अन्तिमवर्णाः तत्र केवलम् उच्चारणसरलार्थं तत्र अस्ति. किन्तु व्याकरणे सूत्रे तेषां प्रयोगः अन्य किमपि विषये नास्ति, केवलम् उच्चारणार्थम् अस्ति. अतः ते सर्वे इत् वर्णाः इति उच्यन्ते. इत् वर्णाः इत्युक्ते त्यक्तव्यं, तत् वर्णं गच्छति, तस्य प्रयोगं न भवति, तदेव अर्थः. अत्र सन्धिकार्यं भवन्तः सर्वे पठितवन्तः किल. मृदुव्यञ्जनानि इत्युक्ते किं, कोऽपि स्मरन्ति वा? तत्र माहेश्वरसूत्राणि मृदुव्यञ्जनानि मृदुव्यञ्जनानि इत्युक्ते हश् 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 हकार हयवरट् लन न्यमङ्गण नम all of this हश्. So all of this इत्युक्ते तत्र किम् अस्ति? तृतीयवर्णः अस्ति, चतुर्थवर्णः अस्ति.
किल अत्र पश्यन्तु अग्रिमवर्गे अहं किमपि अन्ये स्लैड् मध्ये अहं दर्शयिष्यामि हश् इत्युक्ते किम् किन्तु इदानीम् एतदेव जानन्तु माहेश्वरसूत्राणि मुख्यं जानन्ति चेत् सरलं भवति यदा वयं व्याकरणं पठिष्यामः तस्मिन् समये सूत्रम् उपयोगं कृत्वा वयं पठिष्यामः तस्मिन् समये माहेश्वरसूत्राणि आवश्यकम् अतः जानन्तु रटनं कुर्वन्तु के मेमरैस् इट् अस्तु इदानीं किमपि संशयः अस्ति वा संशयः अस्ति चेत् पृच्छन्तु एनी क्वेश्चन्स् अस्तु अस्तु सो अदन्ताः गणाः विषये वयं पठितवन्तः वादिगणः दिवादि तुदादि चुरादि चत्वारः गणाः सन्ति तत्रापि वयं पृथक् कृतवन्तः वादिः तुदादिः एकः गणः दिवादिः चुरादिः अन्तिमगणः इति अन्यतमगणः इति अतः वादिः तुदादिः विषये किमपि संशयः अस्ति चेत् पृच्छन्तु नो चेत् वयम् अग्रे सरेम किमपि संशयः अस्ति वा वादिगणे तुदादिगणे नास्ति भगिनि संशय अस्तु इदानीम् अद्य दिवादिगण चुरादिगण तत्र किं भवति इति पश्यामः अत्र धातुः चतुर्थगणे अस्ति वा अत्र ता कुर्वन्तु वादिगणः तुदादिगणः प्रथमगणः षष्ठः गणः सो नंबर 16 स्मरन्तु 1 and 6 16 इति स्मरन्तु दिवादिगणः चतुर्थगणः चुरादिगणः दशमगणः 410 स्मरन्तु यथा 420 तादृशं 410 इति किमपि स्मरन्तु अतः वादिगणः तुदादिगणः 16 दिवादिगणः चुरादिगणः 410 तादृशं स्मरन्तु अत्र चतुर्थगणे विकरणप्रत्ययः य चतुर्थगणः इत्युक्ते दिवादिगणः तत्र मूलरूपं श्यन् केवलं यकारः अवशिष्यते शकारः नकारस्य लोपः भवति अपगच्छति दे जस्ट डिसपियर वैनिश केवलं यकारः अवशिष्यते दशमगणः इत्युक्ते चुरादिगणः चुरादिगणे अय इति भवति अय कथं भवति इति अहं पूर्वमेव उक्तवती किन्तु इदानीम् अग्रिम स्लैड् मध्ये अपि अहं दर्शयिष्यामि उदाहरणं पश्यामः आदौ नश्यति इति धातुः दिवादिगणस्य धातुः अत्र नश् विकरणप्रत्ययः य तिङ् प्रत्ययः ति योजयित्वा नश्यति इति भवति कथयति कत् योगः अय योगः ति कथयति अत्रापि यति इति अस्ति अत्रापि यति इति अस्ति वयं कथं ज्ञातुं शक्नुमः प्रथमगणस्य वा दशमगणस्य वा इति कथं वयं ज्ञातुं शक्नुमः कुत्र भेदः अस्ति भेदः किमपि तत्र अस्ति वा कोऽपि वक्तुं शक्नोति वा विकरणप्रत्ययः वादिगणे आ and here it is ya न अहं दिवादिगणः नश्यति इति अस्ति किल चतुर्थगणः कथयति इति अस्ति किल तत्र रूपे भेदः अस्ति वा नश्यति कथयति अस्ति अस्ति भगिनि तत् संयुक्ताक्षरम् दिवादिगणे कथयति इति संयुक्ताक्षरं नास्ति तत्र सम्यक् अतः अत्र नश्यति अनन्तरम् अकारः न आगच्छति यथा कत् अनन्तरम् अकारः अस्ति अत्र नश्यति अनन्तरम् अकारः नास्ति अतः वयं ज्ञातुं शक्नुमः नश् अर्ध भवति
अक्षरं नश् इति, किन्तु तत्र कथ इति अस्ति, सम्पूर्णम् अस्ति वर्णः, कंप्लीट लेटर अकारः तत्र अस्ति, कथ इत् प्लस थ इति, किन्तु तत्र नश् केवलं शकारः अस्ति। अतः एतद् दृष्ट्वा वयं वक्तुं शक्नुमः एतद् दिवादिगणस्य एतद् चुरादिगणस्य इति। अतः तत्र पश्यतु, यकारात् पूर्वम् अर्धवर्णः अस्ति वा नो चेत् सम्पूर्णवर्णः अस्ति वा इति पश्यन्तु। अर्धवर्णः एव अस्ति, अर्धमात्रा एव अस्ति, इष् एव अस्ति अत्र। अतः दिवादिगणस्य धातुः तत्र यकारात् पूर्वं त इति सम्पूर्णवर्णः अस्ति, तकारः योगः अ त इति। अतः तत्र चुरादिगणस्य धातुः एव अस्ति, चुरादिगणस्य धातुः एषः इति वयम् अवगन्तुं शक्नुमः। अतः यकारात् पूर्वं किम् अस्ति, इष् इत् तादृशम् अस्ति वा इति पश्यतु। यकारात् पूर्वं नो चेत् थ न तादृशम् अस्ति वा इति पश्यतु। तदनन्तरं वयं वक्तुं शक्नुमः दिवादिगणस्य वा चुरादिगणस्य वा इति। उदाहरणं पश्यामः। सिद्ध इति धातुः सिद्ध्यति, युद् युध्यते, नृत् नृत्यति। एषां धातूनां कृते किमपि कार्यं न भवति, गुणकार्यं नास्ति, सन्धिकार्यं नास्ति, किमपि नास्ति, केवलं वर्णमेलनम् एव तत्र भवति। तदनन्तरम् एतत् सर्वं मिद् मेदयति, तत्र चुरादिगणे गुणकार्यमपि भवति, गुणकार्यमपि चुरादिगणे भवति। यथा भ्वादिगणः तुदादिगणः इत्युक्ते भ्वादिगणे गुणः भवति, तुदादिगणे गुणः न भवति, तादृशं चुरादिगणे गुणः भवति, दिवादिगणे गुणः न भवति। अतः इदानीं स्मरन्तु, गुणः इत्युक्ते केवलं भ्वादिगणे भवति, चुरादिगणे भवति, तुदादिगणे दिवादिगणे गुणः न भवति इति स्मरन्तु। अत्र मिद् इति अस्ति चुरादिगणस्य धातुः, मिद् मेद् इति गुणः भवति इति कारणेन तदनन्तरं विकरणप्रत्ययः तिङ् प्रत्ययः योजयित्वा मेदयति इति भवति। अत्रापि पश्यतु, यकारात् पूर्वम् इद् इति अस्ति दिवादिगणे, अत्र यकारात् पूर्वं दकारः इति अस्ति, इद् इति न, द इति अस्ति। अतः चुरादिगणस्य धातुः, चुरादिगणस्य रूपं लट्लकार रूपम्। चुर् अत्रापि गुणः भवति, अतः चुर् चु चो इति भवति। तदनन्तरम् अयति योजयित्वा चोरयति। वृज् तत्रापि गुणः भवति, अतः ऋ स्थाने अर् इति आदेशः भवति। वर् योगः अय योगः ति वर्जयति, वर्ज योगः अय योगः ति वर्जयति। अत्र भेदः स्मरन् अवगच्छन्ति वा? दिवादिगणस्य चुरादिगणस्य भेदः कः इति किमपि संशयः अस्ति वा? अवगतं भगिनि। अस्तु। अतः दिवादिगणे गुणः नास्ति, चुरादिगणे गुणः अस्ति, गुणः भवति। तदनन्तरम् अर्धवर्णः भवति यकारात् पूर्वं दिवादिगणे, सम्पूर्णवर्णः एव अस्ति यकारात् पूर्वं चुरादिगणे। विषयद्वयमस्ति तत्र, अतः गुणः न भवति, तत्र गुणः भवति चुरादिगणे। किन्तु दिवादिगणे चैत्र महोदय, अहं आं भगिनि म्यूट् अहं कर्तुं I don't know. Mute yourself भगिनि, क्षम्यतां, धन्यवादः। सो दिवादिगणे गुणकार्यं न भवति,
किन्तु तत्र विशेषधातवः इति सन्ति। अजन्तधातुः अतः ऋकारान्तः अस्ति चेत् अजन्तधातु तत्र अन्ते ऋकारः सन्ति, जृ इति धातुः, जृ इति धातुः, केवलं धातुद्वयमेव अस्ति। दिवादिगणे ऋकारान्तधातुः केवलं द्वयमेव अस्ति, जृ छृ इति, जृ झृ इति। सो जृ किमर्थं जीर्यति इति भवति, तत्र गुणकार्यम् इति किमपि न भवति एव, किन्तु कथं जृ जीर् इति भवति? अत्र एकं सूत्रम् अस्ति, तत् सूत्रं किं वदति इत्युक्ते दीर्घ ऋकारान्त धातोः अङ्गस्य अन्तिमवर्णस्य इकारादेशः भवति। अत्र इकारादेशः भवति ऋकारस्य स्थाने, केवलम् इकारादेशः नास्ति, तदनन्तरं रेपः अपि आगच्छति, अस्मात् इकारात् परः रेपः अपि आगच्छति, अतः वर्णद्वयं भवति तत्र आदेशः इर् इति। इ इति एकः वर्णः, रेपः अपि भवति, अतः इर् योजयित्वा इर् इति वर्णः ऋकारस्य स्थाने आदेशः भवति, अतः जिर् इति भवति। ऋकारस्य स्थाने इर् आदेशः भूत्वा जिर् इति भवति। अत्र अन्यदपि सूत्रम् अस्ति, यस्य धातोः अन्ते रेपः वा वकारः वा अस्ति तस्य उपधायां विद्यमानस्य इकारस्य उकारस्य ऋकारवर्णस्य हल् वर्णे परे दीर्घादेशः भवति। वयं सरलतया वयं कथं ज्ञातुं शक्नुमः, अत्र धातोः अन्ते रेपः अस्ति चेत्, वकारः अस्ति चेत् तस्मात् पूर्वं यदस्ति तस्य दीर्घः भवति। अतः रेपः अन्तिमवर्णः अस्ति, अतः तत्र एकं सूत्रमपि अस्ति। तत् सूत्रं किं वदति इत्युक्ते धातोः अन्ते रेपः अस्ति चेत्, वकारः अस्ति चेत् तस्मात् पूर्वं यदस्ति तस्य दीर्घः भवति इति। अतः रेपात् पूर्वं जी इति अस्ति, अतः तस्य दीर्घः भवति, जी इति भवति, अतः एव जिर् जीर् इति भवति। अतः उदाहरणार्थम् उ अस्ति चेत् ऊ इति भवति। अत्र ऋकारः अस्ति चेत् आर् इति भवति, किन्तु इदानीं तस्मिन् विषये चिन्ता मास्तु, केवलं जानन्तु अत्र जृ धातुः ऋकारः अन्ते अस्ति चेत् दिवादिगणे अजन्तधातुः जृ धातुः तत्र अन्ते ऋकारः अस्ति चेत् तस्मिन् स्थाने आदौ इर् इति आदेशः भवति प्रथमसोपाने। तदनन्तरम् अन्यत् सूत्रं वदति जृ, अत्र इज् योगः इर्, अतः जिर् इति भवति। रेपः अस्ति, अन्तिमवर्णः रेपः अस्ति इति कारणेन दीर्घत्वं भवति इति। कस्य दीर्घत्वं? तस्मात् पूर्वं यः वर्णः, इकारः अस्ति चेत् इ इति भवति, उकारः अस्ति चेत् उ इति भवति, ऋकारः अस्ति चेत् ऋ इति भवति। क्षम्यताम्, अहं पूर्वम् उक्तवती आर् इति न, ऋ इति भवति। अत्र इकारः अस्ति, अतः इ इति भवति, अतः जिर् जीर् इति भवति। तदनन्तरं केवलं विकरणप्रत्ययः तिङ् प्रत्ययः योजयित्वा जीर्यति इति भवति। अतः दिवादिगणे ऋकारान्तधातुः द्वयमेव अस्ति। तयोः धातोः अपि किं भवति इत्युक्ते ऋकारस्य स्थाने इर् इति आदेशः भूत्वा अत्र रेपः अन्ते अस्ति इति कारणेन जिकारः जी इति भवति, दीर्घं भवति। अतः जिर् जीर् इति भूत्वा तत्र विकरणप्रत्ययः तिङ् प्रत्ययः योजयित्वा जीर्यति इति भवति। किमपि संशयः अस्ति वा? विशेषधातुः जृ धातुः झृ धातुः द्वयमपि विशेषधातुः। किमर्थं विशेषधातुः इत्युक्ते अत्र
किमपि कार्यं भवति, गुणकार्यं न, किमपि अन्यत् कार्यं भवति। यथा इर् इत्यस्य आदेशः भवति, तदनन्तरं रेपात् पूर्वं दीर्घकार्यं भवति। अवगच्छन्ति वा? किमपि संशयः अस्ति वा? किमपि संशयः अस्ति चेत् पृच्छन्तु। स्पष्टं वा? स्पष्टं वा? भगिनी, अत्र तद् रेफस्य सूत्रं किम् इति वक्तुं शक्यते वा? कः सूत्रः इति? एकनिमिषम्, अत्र वयम् अष्टाध्यायी एव गत्वा वयम् एकवारं पश्य। मम नेट्वर्क् अद्य किञ्चित् मन्दम् अस्ति। सूत्रसङ्ख्या भगिनी, तदेव लिखामः। अत्र धातुः श्यन् इति दिवादिगणस्य मूलविकरणप्रत्ययस्य रूपं तिङ् प्रत्ययः। तदनन्तरं जृ स्थाने जिर् इति भवति। अत्र ऋत इद् धातोः इति सूत्रम्। दीर्घ ऋकारान्त धातोः अङ्गस्य अन्तिमवर्णस्य इकारादेशः भवति। तदनन्तरम् अरन् रपरः इत्यनेन रेपः अपि तत्र आगच्छति, आदेशः भवति। अतः ई रेप, अत्र सूत्रद्वयमस्ति। ई इत्यस्य आदेशः कथं भवति इत्युक्ते ऋतः ऋत इद् धातोः इति सूत्रेण अत्र इकारस्य आदेशः भवति। तदनन्तरम् उरन् रपरः इति सूत्रस्य कारणेन अत्र रेपः अपि आगच्छति। अतः ई रेपः आदेशः अत्र द्वयं भवति, इर् इति भवति। तदनन्तरम् अत्र जिर् इर् इति आदेशः भवति। तदनन्तरं जिर् जीर् इति भवति। किमर्थं जीर् इति भवति चेत् हली च इति सूत्रेण रेपः वा वकारः वा रेप वकारान्त धातोः उपधाभूतस्य इक् वर्णस्य हल् वर्णे परे दीर्घादेशः भवति। अतः रेपः अस्ति चेत्, वकारः अस्ति चेत् अन्ते उपधाभूतस्य उपधावर्णः इक् वर्णः अस्ति चेत्, इक् वर्णः इत्युक्ते किम्? अतः एव माहेश्वरसूत्राणि आवश्यकं ज्ञातव्यम्। इक् इत्युक्ते इ उन् ऋ लृक्। अत्र इकारः अस्ति, उकारः अस्ति, नकारः त्यजतु, केवलम् उच्चारसरलार्थम् अत्र योजितवन्तः। तदनन्तरं ऋ लृ, चत्वारः वर्णाः सन्ति। इक् वर्णाः इत्युक्ते चत्वारः वर्णाः, इ उ ऋ लृ। ये चत्वारः वर्णाः किमपि उपधावर्णः अस्ति चेत् तेषां दीर्घः भवति। अत्र जिर् इति धातौ इकारः अस्ति, अतः तस्य दीर्घः भवति। किन्तु तत्र इतोपि एकः विषयः अस्ति। अहं प्रथमवारं यदा वयं पठिष्यामः पृथक् पृथक् कृत्वा पठिष्यामः चेत् भ्रमः न भवति। अहं सर्वे अपि वदामि चेत् भ्रमः भवति इति कारणेन अहं न उक्तवती। अत्र यदा हल् वर्णः भवति, हल् वर्णः इत्युक्ते कः? व्यञ्जनानि। हल् वर्णः इत्युक्ते व्यञ्जनानि अपि भवन्ति। तदनन्तरं सर्वे यकार सर्व स्वराः त्यक्त्वा हल् इत्युक्ते सर्वाणि व्यञ्जनानि। किमपि हल् वर्णः तत्र परे अस्ति चेत् तदा एव दीर्घः भवति इति अर्थः। अत्र हल् वर्णः अस्ति। कः वर्णः हल् वर्णः?
यकारः हल् वर्णः, अतः तत्र दीर्घः भवति। अतः अत्र सूत्रद्वयमस्ति। जृ धातोः दिवादिगणस्य जृ धातोः त्रयः सूत्राणि, त्रीणि सूत्राणि सन्ति। प्रथमः सूत्रः ऋत इद् धातोः इत्यनेन अत्र इकारादेशः भवति। तदनन्तरं उरन् रपरः इत्यनेन रेपः भवति अत्र आदेशः। अतः इकारः रेपः द्वयमपि अत्र आदेशः भवति। तदनन्तरम् अन्तिमवर्णः रेपः अस्ति चेत् तत्र उपधावर्णस्य दीर्घः भवति इति हलीच इति सूत्रेण भवति। अत्र हलीच इत्युक्ते हल् वर्णः अनन्तरं भवति चेदेव, अत्र हल् वर्णः यकारः इति अस्ति, अनन्तरं परः अस्ति, अतः जिर् जीर् इति भवति। अतः त्रयः सोपानानि सन्ति, किन्तु वयं सरलतया वयं कथं वयं ज्ञास्यामः चेत् केवलं इर् इति आदेशः भवति इति स्मरन्तु। प्रथमसोपाने ऋकारस्य स्थाने इर् इति आदेशः भवति। प्रथमसोपाने इर् आदेशः भवति इति स्मरन्तु। द्वितीयसोपाने जीर् इति दीर्घः भवति। अतः सोपानद्वयम्, इर् आदेशः तदनन्तरं दीर्घः भवति उपधावर्णस्य, अतः जिर् जीर् इति भवति। अतः जीर्यति, जृ इति धातुः तस्य लट्लकाररूपं जीर्यति। जकारः अपि तादृशमेव, जृ इति धातुः अस्ति किल, तदपि तादृशमेव। अत्र जकारः अस्ति, तदनन्तरं ऋकारः अस्ति, ऋकारस्य स्थाने इर् इति आदेशः भवति, अतः जिर् इति भवति। रेपः अन्तिमवर्णः अस्ति, अतः तत्र दीर्घत्वं भवति, उपधावर्णस्य दीर्घः भवति, अतः जिर् जीर् इति भवति। अनन्तरं विकरणप्रत्ययः तिङ् प्रत्ययः योजयित्वा झीर्यति इति भवति। अतः दिवादिगणे गुणकार्यं सन्धिकार्यं नास्ति, किमपि विशेषधातुः इति त्रयः सन्ति, त्रयः विषयाः सन्ति। प्रथमः विषयः अजन्तधातौ ऋकारस्य स्थाने इर् इति आदेशः, तदनन्तरं दीर्घः इति स्मरन्तु। स्पष्टं वा? किमपि संशयः अस्ति वा? नास्ति भगिनि। अस्तु, अहम् अनन्तरं सूत्रमपि तत्र योजयिष्यामि, सूत्रसङ्ख्या किम् इति। लिखितवती भगिनि, चिन्ता नास्ति। अस्तु, अनन्तरम् अजन्तधातुः ओकारान्तः अस्ति चेत्, अत्र केवलं 4 धातवः एव सन्ति दिवादिगणे, ओकारान्तधातवः शो, छो, सो, दो। अत्र ओकारान्तङ्गस्य श्यनि परतो लोपो भवति इत्युक्ते अत्र श्यन् अस्ति, विकरणप्रत्ययः अत्र यकारः अस्ति इति कारणेन तत्र लोपः भवति। कस्य लोपः भवति? ओकारस्य लोपः भवति। अतः शो इति धातुः तत्र ओकारस्य लोपः भवति इति कारणेन केवलं शकारः अवशिष्यते, इष् इति अवशिष्यते। तदनन्तरं विकरणप्रत्ययः यकारः, तिङ् प्रत्ययः ति, अतः श्यति। शो धातुः श्यति, छो धातुः च्यति, सो धातुः स्यति, दो धातुः ध्यति। अत्र ध्यति न, द्यति इत्येव भवति, क्षम्यताम्। अहम् अनन्तरं तत्र
आम् दोषः अस्ति अहम् अनन्तरम् इदानीमेव नोचेत् करोमि द्यति इति भवति ध्यति न द्यति Sho also will be chyati. शोष्यति Sho will be chyati. दट् इस् इच् एव अत्र अत्र पश्यतु तत्र चकारः इत्युक्ते अत्र लघुरेखा अस्ति किल किन्तु तत्र लघुरेखा नास्ति इच् एव एतद् चकारः न इच् अत्र लघुरेखा नास्ति चेत् इच् इति अर्थः अतः अत्र ओकारस्य लोपः भवति इति कारणेन अत्र शकारः ओकारः अस्ति शो धातौ किन्तु ओकारस्य लोपः भवति अतः केवलं शकारः तत्र अवशिष्यते अतः श्यति क्षति स्यति द्यति किमपि संशयः अस्ति वा स्पष्टं वा केवलम् ओकारस्य लोपः भवति तावदेव ओकारान्तदातौ होकारस्य लोपः भवति अनन्तरं वयं पूर्वं यथा दृष्टवन्तः तादृशमेव तत्रापि अत्र पूर्वस्य स्लैड् मध्ये एव अहं उक्तवती रेपः अन्ते भवति चेत् अत्र रेपः वा वकारः वा अत्र जिर् धातोः अन्ते रेपः नो चेत् वकारः एतयोः किमपि एकः वर्णः भवति चेत् तत्र दीर्घं भवति इति अर्थः वयम् आदौ रेपः तस्य उदाहरणं दृष्टवन्तः किन्तु अजन्तधातौ तद् भवति इर् इति आदेशस्य कारणेन रेपः अन्ते भवति अत्र वकारस्य विषये हलन्तधातौ भवति हलन्तधातौ वकारस्य विषये अत्र अन्ते वकारः अस्ति चेत् किं भवति दीर्घं भवति दिव् इति धातुः दीव् इति भवति तदनन्तरं सिव् सीव् सृव् सीव् तत्र दोषः अस्ति क्षम्यतां सृव् श्रीव् इति भवति श्रीव् इति भवति क्षम्यताम् अतः रेपः वा वकारः अन्ते अस्ति चेत् धातोः अन्ते अस्ति चेत् दीर्घः भवति अत्र ऋकारस्य विषये अजन्तधातौ तत्र इर् इति आदेशः भवति अतः अन्ते रेपः अस्ति तत्र दीर्घः भवति जिर् जीर् इति भवति झिर् जीर् इति भवति तथा वकारः धातोः अन्ते अस्ति चेदपि दीर्घत्वं भवति अतः दिव् दीव् सिव् सीव् सृव् स्रीव् ष्टिव् ष्टीव् इति भवति तदनन्तरं विकरणप्रत्ययः तिङ् प्रत्ययः योजयित्वा दिव् दीव्यति सिव् सीव्यति सृव् स्रीव्यति ष्टिव् ष्टीव्यति इति भवति त्रयः विषयाः एव विशेषधातवः दिवादिगणे त्रयः विषयाः किमपि संशयः अस्ति वा स्पष्टं वा संशयः अस्ति चेत् पृच्छन्तु नास्ति भगिनी किञ्चित् प्रीवियस् स्लैड् मध्ये गच्छति वा भगिनी अजन्तधातु ओकारान्त अहं सर्वं शेर् करोमि अतः चिन्ता मास्तु चिन्ता अस्तु अतः अजन्तधातुः विषये विशेषधातवः द्वयः सन्ति ऋकारान्तः ओकारान्तः
हलन्तदातौ केवलं वकारान्तः। अस्तु भगिनि, धन्यवादः। अग्रे सरेम वा? आं भगिनि। इदानीं चुरादिगणः, अतः दिवादिगणविषये विशेषधातवः एव सन्ति, तद्वयं दृष्टवन्तः। इदानीं चुरादिगणः, चुरादिगणे वयं दृष्टवन्तः गुणः भवति इति, किन्तु तत्र गुणः चुरादिधातौ हलन्तधातौ एव भवति, अजन्तधातौ वृद्धिः भवति। स्मरन्तु, चुरादिगणे अजन्तधातौ वृद्धिः भवति, गुणः न वृद्धिः भवति। हलन्तधातौ गुणः भवति, अजन्तधातौ वृद्धिः। वृद्धिः इत्युक्ते अत्र इकारः ईकारस्य स्थाने ऐकारः आदेशः भवति, उकारः ऊकारस्य स्थाने औकारः आदेशः भवति, ऋकारः ऋकारः स्थाने आर् इति आदेशः भवति। गुणः ए ओ अर्, वृद्धिः ऐ औ आर्। स्मरन्तु, गुणः वर्णाः त्रयः सन्ति, ए ओ अर् इति। वृद्धिवर्णाः अपि त्रयः सन्ति, ऐ औ आर् इति। अत्र वृद्धिः भवति। ची धातुः, अत्र ची स्वीकुर्मः, चकारः इकारः इति, ई स्थाने ऐ इति वृद्धिवर्णः आदेशः भवति। तत्रापि सन्धिकार्यं भवति, एचोयवायावः। किमर्थम् इत्युक्ते तत्र ऐ अनन्तरम् अय आगच्छति किल, अत्र अकारः अस्ति ऐ अनन्तरम्, अतः एचोयवायावः इत्यनेन चा इति भवति। तदनन्तरं चा योगः अययोगः ति, चाययति। किमर्थम् अय इति भवति? अत्र निच् प्रत्ययः अस्ति, शप् अस्ति, अत्र नकारस्य चकारस्य लोपः भवति, निच्, अतः इ एव अवशिष्यते, अतः निच् प्रत्ययः इत्युक्ते इ। शप्, तत्रापि शकारस्य पकारस्य लोपः भवति, केवलम् अकारः अवशिष्यते, तत्र गुणः भवति। स्मरन्तु, निच् प्रत्ययः तत्र भवति चेत् तत्र शप् प्रत्ययः योजनसमये गुणकार्यं भवति, तदनन्तरं सन्धिकार्यमपि भवति तत्र। अतः ई स्थाने एकारः आदेशः भवति, तदनन्तरम् एचोयवायावः इत्यनेन ऐ इति आदेशः भवति, अतः अय इति। अतः सरलतया स्मरन्तु, चुरादिगणस्य विकरणप्रत्ययः अय। किमर्थम् अय इत्युक्ते निच् प्रत्ययः शप् प्रत्ययः द्वयमपि योजयित्वा एतादृशम् अय इति भवति। अतः चुरादिगणस्य धातुः स्वीकृत्य ची, तत्र ईकारस्य वृद्धिः ऐ, ऐकारस्य अनन्तरम् एचोयवायावः इत्यनेन आ इति तत्र भवति, तदनन्तरं विकरणप्रत्ययः तिङ् प्रत्ययः योजयित्वा चाययति। अत्र उकारस्य विषये अपि तादृशमेव। अत्र उकारः ऊकारः अस्ति चेत् औ इति वृद्धिवर्णः आदेशः भवति, अतः ऊ स्थाने औ, तदनन्तरम् एचोयवायावः इत्यनेन आव् इति भवति, तदनन्तरं विकरणप्रत्ययः तिङ् प्रत्ययः योजयित्वा धावयति। किमपि प्रश्नः अस्ति वा? अतः ऐ इत्युक्ते आय्, औ इत्युक्ते आव्, तादृशं भवति इति स्मरन्तु। ऐ अनन्तरम् आय्,
औ अनन्तरम् आव्। किमपि संशयः अस्ति चेत् पृच्छन्तु। एतादृशम् अजन्त धातौ भवति चुरादिगणे। स्पष्टं वा? किमपि संशयः अस्ति वा? नास्ति भगिनि। प्रशान्त् महोदय, मधुमति भगिनी, Yeah. स्पष्टं वा? अवगच्छन्ति वा? आं महोदय। अस्तु। अतः My net वृद्धिः वदतु no, भगिनि। my network was bad, so I missed something in between. But I'm just checking this your slide, so I think I'm clear. ओके। अत्र स्मरन्तु, वादिगणे गुणः भवति, चुरादिगणे वृद्धिकार्यं भवति, किन्तु केवलम् अजन्तधातोवेव वृद्धिकार्यं भवति चुरादिगणे। वादिगणे अजन्तधातौ अपि गुणकार्यमेव, हलन्तधातौ अपि गुणकार्यमेव भवति, किन्तु चुरादिगणे अजन्तधातौ वृद्धिकार्यं भवति, हलन्तधातौ गुणकार्यं भवति। Sorry. Ajanta dhato vriddhi and halanta dhato gunakar. चुरादिगणे चुरादिगणे। अत्र वादिगणे तत्र केवलं गुणकार्यमेव सर्वत्र, अजन्तधातौ अपि हलन्तधातौ अपि, किन्तु चुरादिगणे अजन्तधातौ वृद्धि, हलन्तधातौ गुणकार्यम्। अस्तु, अत्र कथं वृद्धि भवति इत्युक्ते अत्र निच् प्रत्ययः अस्ति इति कारणेन, तत्रैव भेदः। वादिगणे निच् प्रत्ययः नास्ति, अतः केवलं गुणकार्यं, किन्तु अत्र निच् अस्ति इति कारणेन, विकरणप्रत्यये निच् अस्ति इति कारणेन वृद्धिकार्यं भवति अजन्तधातौ। अस्तु, ऋकारः भवति चेत् किं भवति? ऋकारः अस्ति चेत् तत्रापि ऋकारस्य स्थाने आर् इति वृद्धिवर्णः आदेशः भवति। तदनन्तरं तत्र एचोयवायवः इत्यस्य अवसरः एव नास्ति, अत्र केवलम् आर् इति अस्ति, तदनन्तरम् अय आगच्छति, अतः केवलं वर्णमेलनमेव भवति, सन्धिकार्यस्य अवकाशः एव, अवसरः एव नास्ति तत्र। अतः गार् योगः अययोगः इति गारयति। वादिगणे अपि तादृशमेव किल, इकारान्त इकारान्त उकारान्त उकारान्तः भवति चेत् गुणकार्यमपि भवति, तदनन्तरं सन्धिकार्यमपि भवति, किन्तु ऋकारः ऋकारः अस्ति चेत् केवलम् अत्र अर् इति आदेशः भवति ऋकारस्य स्थाने वादिगणे, तदनन्तरं विकरणप्रत्ययः केवलं वर्णमेलनं भवति। तृ धातुः, ऋ स्थाने अर्, तदनन्तरम् अकारः ति योजयित्वा तरति इति भवति, केवलं वर्णमेलनं भवति। तादृशमेव तत्रापि केवलं वृद्धिकार्यं भवति, तदनन्तरम् अयति योजयित्वा घारयति इति भवति, सन्धिकार्यमेव नास्ति ऋकारः अस्ति चेत्। किन्तु अत्र चुरादिगणे एकः एव धातुः अस्ति, आकारान्तधातुः न्या इति। न्या इत्युक्ते टु आर्डर् इति अर्थः। वयं पूर्वं पठितवन्तः, न्या इत्युक्ते जानाति इति अर्थे, तत्तु क्रयादिगणस्य धातुः, न्या धातुः, अतः जानाति इत्युक्ते टु अण्डर्स्टाण्ड्, टु नो इति अर्थः। अत्र चुरादिगणे केवलम् एकः एव आकारान्तधातुः अस्ति, न्या इति धातुः, तस्य अर्थः टु आर्डर् इति अर्थः। तत्र पकारस्य आगमः भवति। आकारान्तधातुः अस्ति चेत् चुरादिगणे केवलम् एकः एव अस्ति, अतः चिन्ता मास्तु, तत्र पकारस्य आगमः भवति। अतः आ अनन्तरं प इति पकारस्य आगमः भवति इति कारणेन आप् इति भवति, आस्थाने आप् इति आदेशः भवति, अतः ज्ञापयति।
एतद् नूतनः विषयः, एषः नूतनः विषयः आकारान्तधातुः चुरादिगणे भवति चेत् तत्र पकारस्य आगमः भवति। वयं दृष्टवन्तः वादिगणे आकारान्तः धातुः अस्ति चेत् तत्र पा स्थाने पिब आदेशः भवति, स्था स्थाने तिष्ठ आदेशः भवति इति। अत्र आदेशः न भवति, तत्र पकारस्य आगमः भवति। अतः आ इति वर्णस्य स्थाने आप इति पकारस्य आगमनेन आप इति भवति। अतः न्याप् योगः अययोगः इति ज्ञापयति। किमपि संशयः अस्ति वा? वयम् एतादृशं सरलतया ज्ञातुं शक्नुमः। अत्र केवलम् एकः एव सोपानं त्यक्त्वा अत्र वृद्धिकार्यं तदनन्तरं सन्धिकार्यं भवति। अत्र सन्धिकार्यम् एव मिलित्वा अहं केवलं तत्र इकारस्य स्थाने इकारः अस्ति चेत् इकारः इकारः अस्ति तस्य स्थाने आ इति आदेशः भवति। उकार उकार अस्ति चेत् आव्, ऋकारः ऋकारः अस्ति चेत् आर्। एतादृशमपि वयं स्मर्तुं शक्नुमः। अतः छि धातुः अस्ति चेत् अत्र अन्ते इ अस्ति, तस्य स्थाने आ स्थापयतु, तदनन्तरम् अयति योजयतु। च योगः अयति चाययति। दु ऊकारः अस्ति, तत्र आव् स्थापयतु, तदनन्तरम् अयति योजयतु। सो दाव् योगः अयति धावयति। तादृशमेव ऋकारः अपि ऋ स्थाने आर् स्थापयतु। गार् अयति योजयित्वा घारयति। न्या आकारः अस्ति, तस्मिन् स्थाने आप् स्थापयतु, अयति योजयित्वा ज्ञापयति। एतादृशं वयं सरलतया अपि स्मर्तुं शक्नुमः। तादृशमेव जी धातुः जाययति। ईकारः अस्ति अन्ते, अतः आ अत्र स्थापयित्वा जा इति भवति, जाययति। ज्रि ज्राययति। भू भावयति। वृ वारयति। आकारान्तधातुः एकः एव धातुः न्या धातुः, तत्र पकारस्य आगमः भवति। किमपि संशयः अस्ति चेत् पृच्छन्तु। सिंपल फार्मुला एतादृशं स्मरन्तु, तावदेव। स्पष्टमस्ति भगिनि। प्रशान्त महोदय, मधुमती भगिनी, किमपि संशयः अस्ति वा? न महोदय। आं भगिनि। अग्रे सरेम वा? हलन्तधातुः सरलः एव। किमर्थं चेत् यथा भ्वादिगणे भवति तादृशमेव तत्रापि भवति। किमपि नूतनविषयः इति किमपि नास्ति, तत्र गुणकार्यं भवति। अत्र विल् इति धातुः अस्ति चेत् उपधावर्णः इकारः अस्ति, अतः ई स्थाने एकारः आदेशः भवति। अतः वेलयति, केवलं वर्णमेलनं भवति। भ्वादिगणे अपि तादृशमेव किल। हलन्तधातौ केवलं गुणकार्यं भवति, तदनन्तरं वर्णमेलनं भवति। तादृशमेव चुरादिगणे अपि गुणः भवति, तदनन्तरं केवलं विकरणप्रत्ययः तिङ्प्रत्ययः योजनीयं, वर्णमेलनमेव तत्र भवति, किमपि सन्धिकार्यं नास्ति। अतः वेलयति। वि स्थाने वे। तादृशं बिल् अपि बि स्थाने बे, बि स्थाने बे इति भवति, बेलयति। रिच् रे, रि स्थाने रे भवति,
रेचयति तादृशं तत्र उ अस्ति चेत् किं भवति ई स्थाने ये आदेशः भवति तादृशम् उ अस्ति चेत् कः वर्णः आदेशः ओकारः ओकारः भवति अतः चुर् चोर् इति भवति तदनन्तरम् अयति योजयित्वा चोरयति तुल् किं भवति तोलयति तोलयति मुट् मोटयति मोटयति एतादृशं भवति किन्तु अभ्यासस्य अवकाशः समयः एव नास्ति इति मन्ये अस्तु अग्रिमसप्ताहे वयम् अभ्यासं कुर्मः स्पष्टं वा किमपि संशयः अस्ति वा एकवारम् अहम् एतत् स्लैड् एव दर्शयिष्यामि अत्र वादिगणः चुरादिगणस्य भेदः कः अत्र विकरणप्रत्ययः वादिगणे अकारः भवति तत्र अय इति भवति चुरादिगणे गुणः अजन्तधातौ हलन्तधातौ भवति किन्तु चुरादिगणे वृद्धिः एव भवति अजन्तधातौ गुणः भवति हलन्तधातौ तदनन्तरं तत्र इक् वर्णः अस्ति चेत् सन्ति चेत् इदानीं वयं किञ्चित् माहेश्वरसूत्राणि प्रयोगमपि कुर्मः इक् इत्युक्ते इकारः ईकारः उकारः ऊकारः ऋकारः ऋकारः अत्र गुणः भवति अन्तिमवर्णे अतः तृ धातुः तर् इति भवति तादृशमेव तत्रापि किन्तु तत्र वृद्धिः भवति चुरादिगणे अतः पृ तत्र पार् आर् इति आदेशः भवति वृद्धिः भवति अतः पार् इति भवति अतः वादिगणे गुणः तर् चुरादिगणे वृद्धिः भवति अतः पार् अजन्तधातौ एव वृद्धिः भवति तदनन्तरं हलन्तधातौ द्वयोः विषये अपि किमपि भेदः नास्ति अत्र वादिगणे अपि गुणः भवति चुरादिगणे अपि गुणः एव भवति अतः किट् केट् तत्र मिद् मेद् तदनन्तरं फुट् फोट् चुर् चोर् कृष् कर्ष् वृज् वर्ज् किमपि संशयः अस्ति वा नास्ति भगिनि अस्तु तावदेव अग्रिमसप्ताहे वयम् अभ्यासं कुर्मः इदानीम् एतावता वयं चत्वारः गणाः ज्ञातवन्तः द्वादिगणः तुदादिगणः दिवादिगणः चुरादिगणः इति अहं शेर् करोमि सर्वं स्लैड्स् किमपि संशयः अस्ति चेत् पृच्छन्तु नो चेत् स्थगयामः प्रार्थनाश्लोकम् उक्त्वा केपि वदति वा प्रार्थनाश्लोकम् सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्तिः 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 धन्यवादः धन्यवादः धन्यवादः